इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका साधना शर्मा। प्रशासनेन मेधावी छात्रेभ्यः वित्तीय साहाय्यं प्रदातुं पीएम विद्यालक्ष्मी योजनायै स्वीकृतिः प्रदत्ता। अमेरिकायाः राष्ट्रपतिपदाय निर्वाचनस्य परिणामे डोनाल्ड ट्रम्पः विजयम् अधिगतवान्। प्रधानमन्त्री नरेन्द्र मोदी राष्ट्रपति निर्वाचनस्य विजये श्री डोनाल्ड ट्रम्पाय वर्धनानि प्रदत्तवान्। 55तमः अन्ताराष्ट्रिय चलच्चित्र महोत्सवः अस्य मासस्य 20 दिनाङ्के गोवायां समारप्स्यते। नीति आयोगः जल प्रबन्धन संरक्षण स्थिरताः प्रति जागरूकतां संवर्धयितुम् अद्यारभ्य 15 दिवसीयं जल उत्सवं प्रारब्धवान्। अपि च छठ पूजोत्सवम् अभिलक्ष्य रेल विभागः यात्रिणां यात्रा सौकर्यार्थं 19 विशेष रेलयानानि प्रचालयति। इदानीं वार्ताः विस्तरेण। प्रशासनेन मेधावी छात्रेभ्यः वित्तीय साहाय्यं प्रदातुं पीएम विद्यालक्ष्मी योजनायै स्वीकृतिः प्रदत्ता। मन्त्रिमण्डलोपवेशने गृहीत निर्णयानां विषये अद्य नवदिल्ल्यां वार्ताहरैः साकं सम्भाषमाणः सूचना प्रसारण मन्त्री अश्विनी वैष्णवः सूचितवान् यत् छात्राः उच्चशिक्षा प्राप्तये सरलतया ऋणं प्राप्तुम् अर्हाः भविष्यन्ति। योजनायाः लाभं प्राप्तुं छात्राः एकीकृते अन्तर्जालिके पीएम विद्यालक्ष्मी इत्यस्मिन् पटले आवेदनं कर्तुं शक्ष्यन्ति। अमेरिकायाः राष्ट्रपतिपदाय निर्वाचनस्य परिणामः आगतः। डोनाल्ड ट्रम्पः निर्वाचनेऽस्मिन् विजयम् अधिगतवान्। परिवर्तमानस्य परिदृश्यस्य संकेतस्य सम्प्रापणानन्तरं कमला हैरिसः हार्वर्ड विश्वविद्यालये स्वीयं सम्बोधनं निरस्तं कृतवती। ट्रम्पस्य प्राप्तानां मतानां संख्या विजयाय आवश्यकं या संख्या आसीत् 77,200 इति संख्या ततः अग्रे अस्ति। डोनाल्ड ट्रम्पेण द्वितीय कार्यकाले अमेरिकां सुदृढीकर्तुम् अनेकेषां परिवर्तनानां संकेतः प्रदत्तः। प्रधानमन्त्री नरेन्द्र मोदी राष्ट्रपति निर्वाचनस्य विजये श्री डोनाल्ड ट्रम्पाय वर्धापनानि प्रदत्तवान्। एकस्मिन् सामाजिक अन्तर्जाल सम्पुटके प्रधानमन्त्रिणा उक्तं यत् भारत अमेरिका रणनीतिक सहसम्बन्धं सुदृढं कर्तुं सः उत्सुकः अस्ति। श्रीमोदी वैश्विक शान्तिं स्थिरतां समृद्धिं च प्रवर्धयितुम् उभयोः देशयोः जनानां हिताय मिलित्वा कार्यं कर्तुं च प्रतिबद्धतां प्रकटितवान्। 55तमः अन्ताराष्ट्रिय चलच्चित्र महोत्सवः अस्य मासस्य 20 दिनाङ्के गोवायां समारप्स्यते। 9 दिवसात्मके एतस्मिन् महोत्सवे फिल्म बाजार इत्याख्यस्य 18मं संस्करणं सम्मिलितं भविष्यति, यत् 25 दिनाङ्कं यावत् प्रचलिष्यति। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। समम् एव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूस् ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। नीति आयोगः जल प्रबन्धन संरक्षण स्थिरताः प्रति जागरूकतां संवर्धयितुम् अद्यारभ्य 15 दिवसीयं जल उत्सवं प्रारब्धवान्। अभियानम् इदं प्रधानमन्त्रिणः श्रीमोदिनः कृतसंकल्पनान्तर्गतं विद्यते। विगतवर्षे दिसम्बर मासे आयोजिते तृतीये मुख्यसचिवानां सम्मेलनावधौ नदी उत्सव इत्यस्मिन् आधारितः जल उत्सवस्य विचारः अपि स्थापितः। नीति आयोगः
कथितवान् यत् जल उत्सवोऽयम् अद्यारभ्य 24 दिनाङ्कं यावत् 20 आकांक्षी जनपदेभ्यः मण्डलेभ्यश्च क्रियान्वितो भविष्यति। लोक आस्थायाः महापर्व षष्ठी महापर्व छठ इति अद्य सायंकाले अस्य खरनाविधानं वर्तते यत् खरनाविधानेन सम्पन्नः भविष्यति। श्वः सायं अस्तङ्गमिने सूर्याय शुक्रवासरे च प्रातः काले उदीयमानाय सूर्याय अर्घ्यम् अर्पयित्वा व्रतीणां पारणेन सह एव षष्ठीपर्वणः समापनं भविष्यति। इदं पर्व भेदरहितं सामाजिक समानतां प्रदर्शयति। अस्मिन् वर्षे विभिन्नेषु कारागारेषु च छठ पूजनम् आयोज्यते। मुजफ्फरपुरस्य खुदीराम सेंट्रल जेल मध्ये केचन कारागारबद्धाः इस्लाम भक्ताः अपि छठ पूजनं कारागारे कुर्वन्ति। तत्रैव छठ पूजोत्सवम् अभिलक्ष्य रेल विभागः यात्रिणां यात्रासौकर्यार्थं विशेष रेलयानानि प्रचालयति। अद्य आहत्य 19 उत्सवसम्बद्धानि विशिष्ट रेलयानानि दिल्ली राष्ट्रिय राजधानी क्षेत्राभ्यां देशस्य विभिन्नेभ्यः भागेभ्यः प्रचाल्यन्ते। भागलपुर, अयोध्या, गया, बलिया, पटना, सहरसा, सीतामढ़ी, दरभंगा, कटरा, मुम्बई नगराणां कृते एतानि रेलयानानि सञ्चाल्यन्ते। झारखण्ड राज्ये विधानसभा निर्वाचनस्य प्रथमचरणीय मतदानाय प्रचाराभियानं तीव्रं भूतम्। रक्षामन्त्री भाजपा इति दलस्य वरिष्ठ नेता च राजनाथ सिंहः ह्यः रांची नगरे लोहरदगा इत्यत्र जनसभां सम्बोधितवान्। राजनाथ सिंहः झारखण्ड मुक्ति मोर्चा दलस्य नेतरि मुख्यमन्त्रिणी च हेमन्त सोरेन इत्यस्य उपरि राज्यस्य विनाशस्य आरोपं ख्यापितवान्। उक्तवान् च यत् राज्ये प्रशासन परिवर्तनस्य समयः सम्प्रति समागतः। कांग्रेस दलाध्यक्षः मल्लिकार्जुन खड़गे हजारीबाग स्थलस्य माण्डु क्षेत्रे इंडी संयुतेः प्रत्याशिनां समर्थने प्रचारं कृतवान्। तत्रैव वरिष्ठः झामुमो दलीयः नेता हेमन्त सोरेनः अपि राज्येऽस्मिन् नैकाः जनसभाः सम्बोधितवान्। अत्रावधौ महाराष्ट्रे अपि एकलचरणीय विधानसभा निर्वाचनाय नैर्वाचनिक प्रचाराभियानं द्रुतगत्या विधीयते। लोकसभायां विपक्षनेता कांग्रेस दलीयः राहुल गांधी नागपुर मुम्बई नगरयोः प्रचारं करिष्यति। प्रसिद्धायाः लोकगायिकायाः शारदा सिन्हा इत्यस्याः निधनं नवदिल्ली नगरे जातम्। राष्ट्रपतिः प्रधानमन्त्री च शोकं प्रकटितवन्तौ। सुप्रसिद्धायाः लोकगायिकायाः शारदा सिन्हा इत्यस्याः गतरात्रौ नवदिल्ली नगरे निधनं जातम्। सा 72 वर्षीया आसीत्। सा राष्ट्रिय राजधान्याः अखिल भारतीय आयुर्विज्ञान संस्थायाम् अन्तिमं श्वासं गृहीतवती। भोजपुरी मैथिली लोकगीतानां कृते प्रसिद्धा शारदा सिन्हा पद्मश्री, पद्मभूषण, संगीत नाटक अकादमी आदिभिः पुरस्कारैः सम्मानिताः अभवत्। राष्ट्रपतिः द्रौपदी मुर्मुः तस्याः निधने दुःखं प्रकटितवती। अन्ते पुनरेकवारं मुख्याः वार्ताः। प्रशासनेन मेधावी छात्रेभ्यः वित्तीय साहाय्यं प्रदातुं पीएम विद्या लक्ष्मी योजनायै स्वीकृतिः प्रदत्ता। अमेरिकायाः राष्ट्रपतिपदाय निर्वाचनस्य परिणामे डोनाल्ड ट्रम्पः विजयम् अधिगतवान्। प्रधानमन्त्री नरेन्द्र मोदी राष्ट्रपति निर्वाचनस्य विजये श्री डोनाल्ड ट्रम्पाय वर्धापनानि प्रदत्तवान्। 55तमः अन्ताराष्ट्रिय चलच्चित्र महोत्सवः अस्य मासस्य 20 दिनाङ्के गोवायां समारप्स्यते। नीति आयोगः जलप्रबन्धन संरक्षण स्थिरताः प्रति जागरूकतां संवर्धयितुम् अद्यारभ्य 15 दिवसीयं जल उत्सवं प्रारब्धवान् इति वार्ताः।